विश्वं देहमापादतमस्तकः तस्य मध्ये मन्निशिखा अनीयोऽर्था व्यवस्थितः नीलतो यदमध्यस्तात् विद्युल्लेखे महात्मनः नीवादशोकवत्तन्वी पीताभात्मत्यनूपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मतशिवद्दः हरिस्तेन्द्रस्तोक्षरः परमध्वराट् जातवेदसे सनवामसोममरादीयतो निदहादिवेदः सनः परिषदति दुर्गानि विश्वानामेव विन्धन्तुरिता इग्निः तामड्यवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरधे नमः अग्ने त्वं वादयानभ्यो अस्मान् स्वस्ति भरतदुर्गानि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवानोकायतनयाय हियोः विश्वानिनो दुर्गः जातवेदस्तिन् बन्धनावादधिराधिपतिः अग्ने त्रिवर्णधा गुरुनानो अस्माकं बोध्यविदा